सुधियः श्रोतारः, भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च आकाशवाण्याः श्रव्य संस्कृत पत्रिकायाः संस्कृत साप्ताहिक्याः नूतनेऽस्मिन् अंके। अहमस्मि दिव्यानन्द झा। प्रियाः श्रोतारः, वयं सुष्ठु जानीमः यत् वित्तस्य विद्यायाः च कियन् महत्त्वम् अस्माकं जीवने, परं तयोः सम्यक् उपार्जनं कथं भवेत् इत्येतत् स्पष्टीकरोति सुभाषितमुखेन सुमधुरेण स्वरेण अस्मदीया सहयोगिनी लता आर्यः। शृणुमस्तावत्। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्, क्षणे नष्टे कुतो विद्या, कणे नष्टे कुतो धनम्। सीखने के लिए हर क्षण का उपयोग करना चाहिए और इसे संरक्षित करने के लिए हर छोटे सिक्के का उपयोग करना चाहिए। क्षण को नष्ट करके शिक्षा प्राप्त नहीं की जा सकती और सिक्कों को नष्ट करके धन प्राप्त नहीं किया जा सकता। मित्राणि, सम्प्रति अग्रे सरामः प्रसंग प्रभागं प्रति। पवित्रेऽस्मिन् श्रावणे मासे लयतालपूर्वकं भगवतः शिवस्य स्तवनं करोति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय, नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय, नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय, नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ॐ नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ॐ नमः शिवाय। अहो, मधुरं भावभरितं च स्तवनम्। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। प्रधानमन्त्रिणः नरेन्द्र मोदिनः मालदीव राष्ट्रपतेः इब्राहिम मोहम्मदस्य मध्ये जाते सम्भाषणे बहूनि सन्धिपत्राणि हस्ताक्षरितानि। प्रधानमन्त्रिणा गुजरातराज्ये धर्मपुरे 30 कोट्यधिक रूप्यकात्मिकाः श्रीमद् राजचन्द्र मिशन नामधेयाः विभिन्नाः परियोजनाः उद्घाटिताः। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः कम्बोडियायाः नोम पेन्ह प्रान्ते आसियान भारत विदेशमन्त्रिणाम् उपवेशने भागं गृहीतवान्। उपवेशनेऽस्मिन् स्वास्थ्य, कृषि, शिक्षा सम्बद्ध विषयाः चर्चिताः। केन्द्रीय विश्वविद्यालय प्रवेश परीक्षा 17 प्रदेशेषु बहुषु केन्द्रेषु च प्राविधिक प्राशासनिक कारणैः स्थगिता। पिंगली वेंकैया वर्यस्य 46-उत्तर-100तमी जयन्ती नवदिल्ल्यां तिरंगोत्सव रूपेण आमानिता। पात्राचौल धनशोधन प्रकरणे शिवसेना दलस्य सांसदः संजय राउतः प्रवर्तन निदेशालयस्य निग्रहणे वर्तते। महिला क्रिकेट द्वन्द्वे भारतदेशेन पाकिस्तानदेशः 8 क्रीडकैः पराजितः। मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते दिल्लीस्थस्य इन्दिरा गान्धी राष्ट्रिय कलाकेन्द्रस्य पाण्डुलिपि विभागे मुख्य सम्पादकाः डॉक्टर कीर्तिकान्त शर्मा महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉक्टर शर्मवराणां विचारान्।
बाल्यकाले गुरुमुखेन शुक्लयजुर्वेदस्य साङ्गोपाङ्गम् अध्येतारः, किञ्च अनेकेभ्यः वर्षेभ्यः अध्यापनमाध्यमेन इमां वैदिकीं शिक्षां सहस्राधिकछात्रेभ्यः निःशुल्कं वितरितवन्तश्च सन्ति कीर्तियुताः विद्वांसः डॉक्टर कीर्तिकान्त शर्मवर्याः, ये हि आकाशवाण्याम् अस्माकं सह विशेषसंवादाय अद्य सन्ति उपस्थिताः। आचार्याः, स्वागतं भवद्भ्यः संस्कृत साप्ताहिकी इति कार्यक्रमे। आचार्याः सुनील जोशी महोदयाः, अस्मिन् संस्कृत साप्ताहिक कार्यक्रमे श्रीमद्भिः भवद्भिः अहं समाहूतः इति महतः प्रमोदस्य विषयः। अतः अहम् अत्र भवतां समुपस्थितानां च साभारम् अभिनन्दनं कार्तज्ञं च व्याहरामि। आचार्याः, भवन्तः सन्ति ब्राह्मी, खरोष्टी, शारदादि अनेकासां लिपीनां ज्ञातारः। अतः अहं सर्वप्रथमं ज्ञातुमिच्छामि यत् संस्कृतस्य विद्यार्थिनां कृते देवनागरी इति लिप्याः अतिरिक्तं भारतीय लिपीनां ज्ञानं किमर्थं भवति आवश्यकम्? भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति भवन्तः सर्वे अपि जानन्ति यद् अस्माकं भारतीयानां वैदिकसंस्कृतिः अस्मिन् संसारे सर्वत्र सम्प्रतिष्ठिता, समाख्याता, महत्त्वपूर्णा च। वेदोऽखिलो धर्ममूलम्, अस्माकं संस्कृतेः धर्मस्य च मूलम् अखिलो वेदः। वेदानां सम्यग्ज्ञानार्थं वेदाङ्गादिग्रन्थाः अध्येयाः खलु। एते वेदाङ्गशास्त्रादिग्रन्थाः अस्मत्पूर्वजैः हस्तेन लिखिताः। यथा वेद, संहिता, ब्राह्मण, आरण्यक, उपनिषदः। वेदांग इति शिक्षा, व्याकरण, छंद, ज्योतिष, निरुक्त, कल्प इत्यादि। आगम, यंत्र, मंत्र, तंत्र, दर्शन, पुराण, इतिहास, विज्ञान, ज्योतिष, गणित, वास्तु, शिल्प, भूगोल, कला, संगीत, नाट्य, काव्य, व्याकरण, कोश, आयुर्वेद, धनुर्वेद, अर्थशास्त्र, कृषिशास्त्र, विमानशास्त्र, मानवशास्त्र, जैन एवं बौद्ध साहित्य इत्यादयो विषयाः तद् हस्तलिखितग्रन्थेषु विद्यन्ते। एते हस्तलिखितग्रन्थाः पाण्डुलिपि नाम्ना प्रसिद्धाः सन्ति। अतः पाण्डुलिपिग्रन्थेषु अस्माकं वेदस्य, भारतीयसंस्कृतेश्च सर्वमपि ज्ञानं विज्ञानं च सन्निहितं वर्तते। अतएव पाण्डुलिपिग्रन्थाः अस्मभ्यम् अत्यन्तं महत्त्वपूर्णाः विद्यन्ते। एते पाण्डुलिपिग्रन्थाः देवनागरीलिपिम् अतिरिच्य शारदा ग्रन्थ, नेवारी, नन्दिनागर्यादि पुरातनीय विभिन्नलिपिषु अपि लिखिताः वर्तन्ते। वस्तुतः एताः सर्वाः अपि लिपयः ब्राह्मीलिपेः समुद्भूताः सन्ति। परं ब्राह्मीलिपि लिखिताः पाण्डुलिपयः न सन्ति। तदपि ऐतिहासिकदृष्ट्या ब्राह्मीलिप्यां प्रस्तरेषु ताम्रादिपत्रेषु लिखिताः अभिलेखाः अतीव महत्त्वपूर्णाः भवन्ति। अस्मात् कारणात् वेदाङ्गशास्त्रादिग्रन्थानां सम्यग्ज्ञानार्थं विद्यार्थिभिः पाण्डुलिपीनाम् अध्ययनम् अवश्यं कर्तव्यम्। तथा अध्येयाः शिक्षणीयाश्च एताः ब्राह्मी, शारदा, नेवारी, नन्दिनागर्यादयः सर्वा लिपयः। आचार्याः, भवन्तः सुदीर्घकालात् अनेकासां पाण्डुलिपीनां सम्पादनकार्यं मुख्यसम्पादकरूपेण इन्दिरा गान्धी राष्ट्रिय कला केन्द्रे कुर्वन्तः सन्ति। अतः भवन्तः अस्माकं श्रोतृजनान् बोधयन्तु यत् वस्तुतः आसां पाण्डुलिपीनां किमस्ति महत्त्वं, किञ्च एतासु लिपिषु कीदृशम् अस्ति विशिष्टं विज्ञानम् उपलब्धम्। यथा अहं पूर्वमपि उक्तवान् यद् अस्माकं पाण्डुलिपिग्रन्थाः भारतीयसंस्कृतेः ज्ञानविज्ञानस्य च निधिः वर्तते। यथा वेद, संहिता,
ब्राह्मण आरण्यक उपनिषदादयः वेदांगम शिक्षा व्याकरण छंद ज्योतिष निरुक्त कल्पाश्च आगम यंत्र मंत्र तंत्र दर्शन पुराण इतिहास विज्ञान ज्योतिष गणित वास्तु शिल्प भूगोल कला संगीत नाट्य काव्य व्याकरण कोश आयुर्वेद धनुर्वेद अर्थशास्त्र कृषिशास्त्र विमानशास्त्र मानवशास्त्र जैन एवं बौद्ध साहित्य इत्यादयो विषयाः तद हस्तलिखित ग्रंथेषु विद्यन्ते। भवन्तो जानन्ति यत् सर्वमपि विज्ञानं वेदादेव समुद्भूतं तथा ज्योतिर्विज्ञानं यत्र आकाशीय ग्रह नक्षत्राणां ज्ञानं वर्तते वास्तुविज्ञानं यत्र वस्तोः गृहस्य विज्ञानम् अर्थात् गृहे दिशा विदिशाम् आधृत्य कथं निर्माणं कर्तव्यम् इति ज्ञानं वास्तुशास्त्रे विहितम्। आयुर्विज्ञानम् आयुर्वेदः चिकित्सा विज्ञान विषयेपि सर्वेपि जानन्ति अतः तद्विषये किमपि न वक्तव्यम्। धनुर्वेदे अस्त्रशस्त्राणां विषयेपि भवन्तः जानन्ति खलु अतएव तदपि ज्ञातव्यम्। विमानशास्त्रम् अर्थात् विमान निर्माण विषयकं विज्ञानं विमानशास्त्रे वर्णितमस्ति। भारद्वाजस्य वैमानिकशास्त्रं प्रसिद्धं वर्तते तथा प्रकाशितमपि च वर्तते। एवमेव कृषिविज्ञानम् अत्रापि कृषिपराशरः नामको ग्रन्थः पाण्डुलिपिषु वर्तते तत् कृषिविषयकं विशिष्टं ज्ञानं विद्यते। एवमेव शिल्पादिशास्त्राणां विषयेपि अवगन्तव्यम्। एवं प्रकारेण पाण्डुलिपिग्रन्थाः ज्ञानविज्ञानस्य च आगाराः भवन्ति। अतएव पाण्डुलिपीनां विशिष्टं महत्त्वम् उपयोगिता च वर्तते। आचार्याः भवद्भिः आकाशवाणी श्रोतृजनेभ्यः प्राचीन भारतीय वाङ्मयस्य अनुसन्धान हेतोः अध्ययन हेतोः परिशीलन हेतोश्च लिपीनां पाण्डुलिपीनां च यन्महत्त्वं प्रतिपादितं तेन निश्चयेन सर्वेभ्यः कृते एका नवीना दृष्टिः प्राप्यते। अतः कार्यक्रमस्य अस्य श्रोतृजनपक्षतः अहं भवताम् अस्य विशेष संवादस्य कृते वितनोमि विशेषं धन्यवादम्। नमो नमस्ते। संस्कृत साप्ताहिकी कार्यक्रमे पाण्डुलिपि विषयकं समुचितं प्रश्नं पृष्ट्वा महत्सम्मानं प्रदत्तम्। अतो भवन्तः सर्वेपि धन्यवादार्हाः भवन्तु इति। डॉक्टर कीर्तिकान्त शर्मा महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत प्रेमिणः आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। वैश्विक संस्कृत मंच संबद्धस्य प्रकल्पस्य विदुषी समूहद्वारा संस्कृत दिवसम् अथ रक्षाबन्धन पर्व उपलक्ष्य विशिष्टं व्याख्यानम् ऐषमः दशम्यां तिथौ सायं 6:30 आयोजयिष्यते। अन्तर्जालमाध्यमेन आयोजयिष्यमाणस्य व्याख्यानस्य विषयः अस्ति संस्कृत साहित्ये श्रावणपूर्णिमायाः महत्त्वम् इति। छत्तीसगढ़ संस्कृत सेवा संस्थानेन 15 दिवसात्मकः संस्कृत महोत्सवः अगस्त 3 दिनाङ्कतः आयोज्यते। अन्तर्जालमाध्यमेन सायंकाले 4 आयोज्यमानस्य एतत् महोत्सवस्य विषयः नूतन शिक्षानीतौ संस्कृतस्य महत्त्वम् इति अस्ति। वडोदरा समीपस्थिते नीलकण्ठधाम पोचाई स्थले आजादी का अमृत महोत्सव इत्येतस्य अन्तर्गतं स्वामिनारायण गुरुकुल राजकोटस्य तत्त्वावधाने राष्ट्रिय संस्कृत शास्त्रार्थस्य आयोजनं विहितं यत्र अनेकेषां संस्कृत विश्वविद्यालयानां कुलपतयः सहायकाचार्याश्च सहभागितां कृतवन्तः। समेऽपि विद्वांसः गुजरातस्य राज्यपालेन सम्मानिताः। गुजरातस्य राज्यपालेन आचार्य देवव्रतवर्येण संस्कृताचार्याय प्रोफेसर रामनारायण द्विवेदीवर्याय संस्कृत संस्कृति रक्षक सम्मानं प्रदत्तम्। प्रोफेसर द्विवेदीवर्यः काशी हिन्दू विश्वविद्यालये व्याकरण विभागस्य अध्यक्षः अस्ति। उत्तराखण्डस्य डॉ शिवानंद नौटियाल राजकीय स्नातकोत्तर महाविद्यालयस्य अथ मुंगेर विश्वविद्यालयस्य RDNDJ महाविद्यालयस्य संयुक्त तत्त्वावधाने 17 दिवसीया कार्यशाला जुलाई 30 दिनाङ्कतः अगस्त 5 दिनाङ्कं यावत् आयोजिता यत्र पण्डितराज जगन्नाथस्य काव्यशास्त्रीयम् अवदानम् अधिकृत्य विद्वांसः निजविचारान् उपस्थापितवन्तः।
एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य बालमनोवल्लरी प्रभागे मम सहयोगिनी साधना शर्मा प्रस्तौति बालकाव्यमेकम्। बालाः, अद्य अहम् एकं बालगीतं श्रावयामि। बालगीतस्य शीर्षकः अस्ति दिनचर्या। प्रातः काले स्मरणीयम् दन्तधावनं करणीयम्, सम्यक् स्नानं करणीयम्, दीवस्मरणं करणीयम्, विद्याभवनं गमनीयम्, तत्र पठनं करणीयम्, सायं नाट्यं नटनीयम्, रात्रौ शयनं शयनीयम्। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिंदी बांग्ला भाषा संगमम्। प्रथमं वाक्यमस्ति त्रिवर्णध्वजः भारतस्य राष्ट्रीय ध्वजः अस्ति। पहला वाक्य है भारत का राष्ट्रीय ध्वज तिरंगा झंडा है। बंगाली में भारतेर जातीय पताका तिरंगा पताका। द्वितीयं वाक्यमस्ति राष्ट्रीय ध्वजस्य मध्ये नीलवर्णस्य चक्रः अस्ति। दूसरा वाक्य है राष्ट्रीय ध्वज के बीच में नीले रंग का चक्र है। बंगाली में जातीय पताकार माझखाने एकटी नील वृत्त रयेछे। तृतीयं वाक्यमस्ति ध्वज मध्ये चक्रे 24 अराः सन्ति। तीसरा वाक्य है ध्वज के मध्य में स्थित चक्र में 24 तीलियां हैं। बंगाली में जातीय पताकार माझखाने अवस्थित चक्रे 24 मुखपात्र रयेछे। चतुर्थं वाक्यमस्ति एते अराः अहोरात्रं परिश्रमस्य परिचायकाः सन्ति। चौथा वाक्य है यह तीलियां अहर्निश परिश्रम करने का परिचायक हैं। बंगाली में एई मुखपात्र किंबा अहर्निश दिन रात्र परिश्रमेर लक्षण। पंचमं वाक्यमस्ति देशे राष्ट्रीय उत्सवेषु त्रिवर्णध्वजस्य ससम्मानम् उत्तोलनं भवति। पांचवा वाक्य है पूरे देश में राष्ट्रीय उत्सवों पर तिरंगा झंडा फहराया जाता है। बंगाली में सारा देशे जातीय उत्सवे तिरंगा पताका उत्तोलन करा होय। धन्यवादाः। संस्कृत भाषाया सह बांग्ला भाषायाः अयं संयोगः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। अगस्त मासस्य प्रथमे दिनाङ्के आसीत् प्रख्यातस्य स्वातन्त्र्यवीरस्य लोकमान्य बालगंगाधर तिलकवर्यस्य पुण्यतिथिः। अगस्त मासस्य तृतीये दिनाङ्के आसीत् सुप्रसिद्धस्य हिन्दी कवेः मैथिली शरणगुप्तवर्यस्य जन्मदिवसः। मासेऽस्मिन् चतुर्थे दिनाङ्के आमानिता भक्तवरस्य तुलसीदासस्य जयन्ती। सहृदयाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी sanskritabhikee@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्। जयतु संस्कृतम्, जयतु भारतम्।